श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डं द्विनवतितमः सर्गः। भरतेन साञ्जलिबन्धं चित्रकूटमार्गं प्रति पृष्टो भरद्वाजस्तं प्रत्यध्वानं प्रदर्श्य वन्दमानानां तिसॄणां मातॄणां नामधेयान्य पृच्छत। भरतो अत्येकैकस्याश्चरितपूर्वकं तानि निवेद्य सेनां सन्नाह्य परिजनसहिताश्चित्रकूटं प्रतस्थे। ततस्तां रजनीं व्युष्य भरतः सपरिच्छदः कृतातिथ्यो भरद्वाजं कामादभि जगामः। तं ऋषिः पुरुषव्याघ्रं प्रेक्ष्य प्राञ्जलिमागतं हुताग्निहोत्रो भरतं भरद्वाजोऽभ्यभाषत। कच्चिदत्र सुखा रात्रिस्तवास्मद्विषये गता समग्रस्ते जनः कच्चिदातिथ्ये शंसमेन घ। तमुवाचाञ्जलिं कृत्वा भरतोऽभिप्रणस्य च आश्रमादुपनिष्क्रान्तं उषितुत्तम तेजसम्। सुकोषितोऽस्मि भगवन् समग्रबलवाहनः बलवत्तर्पितश्चाहं बलवान् भगवन् त्वया। अपेतक्लमः सन्तापा सुभिक्षा सुप्रतिश्रयाः अपि प्रेष्यानुपादाय सर्वे स्म सुसुकोषिताः। आमन्त्रयेऽहं भगवन् कामं त्वां ऋषिसत्तम समीपं प्रस्थितं भ्रातुर्मैत्रेणेक्षस्व चक्षुषा। आश्रमं तस्य धर्मज्ञ धार्मिकस्य महात्मनः आचक्ष्व कमतो कतमो मार्गः किया नीति च शंसमे। इति पृष्टस्तु भरतं भ्रातुर्दर्शनलालसं प्रत्युवाच महातेजा भरद्वाजो महातपाः। भरतार्थतृतीयेषु योजनेष्वजने वने चित्रकूटगिरिस्तत्र रम्यनिर्धरकाननः। उत्तरं पार्श्वमासाद्य तस्य मन्दाकिनी नदी पुष्पितद्रुमसञ्छन्ना रम्यपुष्पितकानना। अनन्तरं तस्य सरित् चित्रकूटं च पर्वतं तयोः पर्णकुटीं तात तत्र तौ वसतौ ध्रुवं। दक्षिणेन च मार्गेण सव्यदक्षिणमेव च गजवाजि समाकीर्णां वाहिनीं वाहिनीपते। वाहय स्व महाभाग ततो द्रक्ष्यसि राघवम्। प्रयाणमिति च श्रुत्वा राजराजस्य योषितः हित्वा यानानि यानार्हा ब्राह्मणं पर्यवारयन् वेपमाना कृशादीना सह देव्या सुमित्रया कौसल्या तत्र जग्राह कराभ्यां चरणौ मुनेः। असमृद्धेन कामेन सर्वलोकस्य गर्हिता कैकेयी तत्र जग्राह चरणौ सव्यपत्रपां। तं प्रतिक्षणमागम्य भगवन्तं महामुनिम् अदूराद् भरतस्यैव तस्थौ दीनमनास्तदा। तत्र पप्रच्छ भरतं भरद्वाजो महामुनिः विशेषं ज्ञातुमिच्छामि मातॄणां तव राघव। एवमुक्तस्तु भरतो भरद्वाजेन धार्मिकः उवाच प्राञ्जलिर्भूत्वा वाक्यं वचनकोविदः। यामि मां भगवन्तीनां शोकानशनकर्षितां पितुर्हि महिषीं देवीं देवतामिव पश्यसि। येषां तं पुरुषव्याघ्रं सिंहविक्रान्तगामिनं कौसल्या सुषुवे रामं दातारमदितीर्यथा। अस्या वासभुजं श्लिष्टा या सा तिष्ठति दुर्मनाः। इयं सुमित्रा दुःखाता देवी राज्ञश्च मध्यमा
कर्णिकारस्य शाखेव शीर्णपुष्पावनान्तरे एतस्यास्तौ सुतौ देव्याः कुमारौ देववर्णिनौ उभौ लक्ष्मणशत्रुघ्नौ वीरौ सत्यपराक्रमौ यस्याः कृते नरव्याघ्रौ जीवनाशमितो गतौ राजा पुत्रविहीनश्च स्वर्गं दशरथो गतः क्रोधनामकृतप्रज्ञां धृप्तां सुभगमानिनीम् ऐश्वर्यकामां कैकेयीम् अनार्यमार्यरूपिणीम् ममैतां मातरं विद्धि नृशंसां पापनिश्चयां यथो मूलं हि पश्यामि व्यसनं सहदात्मनः इत्युक्त्वा नरशार्दूलो बाष्पगत् गदया गिरां विनिश्वस्य च विनिश्वस्य सतां राक्षः क्रुद्धो नाग इव वसन् भरद्वाजो महर्षिस्तं ब्रुवन्तं भरतं तदा प्रत्युवाच महाबुद्धिरिदं वचनमर्थवित् न दोषेणावगन्तव्या कैकेयी भरतद्वया त्वया रामप्रव्राजनं यो तत् सुखोदर्कं भविष्यति देवानां दानवानां च ऋषीणां भावितात्मनां हितमेव भविष्याद्धि रामप्रव्राजनादिह अभिवाद्यतु संसिद्धः कृत्वा चैनं प्रदक्षिणम् आमन्त्र्य भरतसैन्यं युज्यतामिति चाब्रवीत् ततो वाजिरतान् युक्त्वा दिव्यान् हेम विभूषितान् अद्यारोहत् प्रयाणार्थम् बहून् बहुविधो जनः गजकन्या गजाश्चैव हेमकक्ष्या फताकिनः जीमूता इव धर्मान्ते सघोषाः सम्प्रतस्थिरे विविधान्यपि यानानि महान्ति च लघूनि च प्रययुः सुमहार्हाणि पादैरपि पदातयः अतयानप्रवेकैस्तु कौसल्या प्रमुखा स्त्रियः रामदर्शनकाङ्क्षिण्यः प्रययुर्मुदितास्तदा चन्द्रार्करतरुणाभासां नियुक्तां शिबिकां शुभाम् आस्ताय प्रययो श्रीमान् भरतः सपरिच्छदः मा प्रयाता महासेना सा प्रयाता महासेना गजवाजिसमाकुला दक्षिणां दिशमामृत आवृत्य महामेघ इवोत्थितः वनानि च व्यतिक्रम्य जुष्टानि मृगपक्षिभिः गङ्गायाः परवेलायां गिरिष्वत नदीष्वपि सा सम्पृष्ट द्विपवाजियूता वित्रासयन्ति मृगपक्षिसङ्घान् महद्वनं तत्प्रविगाहमाना रराजसेना भरतस्य तत्र इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे द्विनवतितमः सर्गः।